सहनावतो सहनौ भुनक्तो सहवीर्यंकरवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः। ॐ शान्ति शान्ति शान्तिः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ या देवी सर्वभूतेषु आत्मरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ ऐं ह्रीं श्रीं क्लीं सौः श्री आदिबलाशक्तिमात्रे नमः। ॐ अथ श्री दुर्गासप्तशती शास्त्रस्य पारायणस्य शास्त्रोक्त उपसंहारः। श्रीमातु अनुग्रहसिद्ध्यर्थं कृपाकटाक्षसिद्ध्यर्थं अस्मिन् जन्मनि एव मातुः दर्शनात्मानुभूतिप्राप्त्यर्थं सनातनधर्मवैदिकसंस्कृतेः पुनरुत्थानपुनर्जागरणेषु व्याप्त्यर्थं च। ॐ अथ विनियोगः। ॐ श्रीगणपतिर्जयति। ॐ अस्य श्रीनवार्णमन्त्रस्य ब्रह्मविष्णुरुद्रानुशयः गायत्री उष्टिक अनुष्टुप छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्रीमहाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः। ॐ ब्रह्मा विष्णुरुद्रऋषिभ्यो नमः शिरसे स्वाहा। गायत्री उष्टिक अनुष्टुप छन्दोभ्यो नमः मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः हृदि ऐं बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादयोः क्लीं कीलकाय नमः नाभौ ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे इति मूलेन करौ संशोध्य करन्यासः। ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डायै अनामिकाभ्यां नमः ॐ विच्चे कनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे करतलकरपृष्ठाभ्यां नमः ॐ ऐं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा। ॐ क्लीं शिखायै वषट् ॐ चामुण्डायै कवचाय हुम् ॐ विच्चे नेत्रत्रयाय वषट् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अस्त्राय वट अक्षरन्यासः। ॐ ऐं नमः शिखायाम् ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः वामनेत्रे ॐ चां नमः दक्षिणकर्णे ॐ मुं नमः वामकर्णे ॐ डां नमः दक्षिणानासापुटे दक्षिणनासापुटे ॐ यैं नमः वामनासापुटे ॐ विं नमः मुखे ॐ छें नमः गुह्ये। एवं विन्यस्य अष्टवारमूलेन व्यापकं कुर्यात् दिन्यासः। ॐ ऐं प्राच्यै नमः ॐ ऐं आग्नेयै नमः ॐ ह्रीं दक्षिणायै नमः ॐ ह्रीं नैऋत्यै नमः ॐ क्लीं प्रतीच्यै नमः ॐ क्लीं वायव्यै नमः ॐ चामुण्डायै उदीच्यै नमः ॐ चामुण्डायै ऐशान्यै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ऊर्ध्वायै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे भूम्यै नमः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिगान् शूलं भुशुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्स्वपिते हरौ कमलजः हन्तुं मधुं कैटभम् अक्षस्रक्परशुं गदेषु कल्कुलिशं पद्मं धनुकुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिवमर्दिनीं यमः लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकं हस्ताब्जैर्दधतीं घनान्तविलसत् सीतां सुतुल्यप्रभां गौरीदेहसमुद्भवां त्रिजगताम् आधारभूतां महा पूर्वाम् अत्र सरस्वतीम् अनुभजे शुम्भादिदैत्यार्धिनीम्। ॐ ॐ मां माले महामाये सर्वशक्तिस्वरूपिणे चतुर्वर्गस्त्वयिन्यस्तः तस्मान्मे सिद्धिदा भव। ॐ अविघ्नं कुरु माले त्वं गृह्णामि दक्षिणेकरे जपकाले च सिद्ध्यर्थं प्रसीद मम सिद्धये। ॐ गुह्याति गुह्य गोस्त्री त्वं गुहा गृहाणास्मत्कृतं जपम्
सिद्धिर्भवतु मे देवी त्वत्प्रसादान् महेश्वरी करन्यासः ओम ह्रीम अंगुष्ठाभ्याम नमः ओम चम तर्जनीभ्याम नमः ओम डिम मध्यमाभ्याम नमः ओम कामनांकाभ्याम नमः ओम यम कनिष्ठिकाभ्याम नमः ओम ह्रीम चंडिकायै करदलकरपुष्टाभ्याम नमः हृदयादिन्यासः ओम खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिणी चापिनी बाण भुशुण्डी परिघायुध हृदयाय नमः ओम शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घंटा स्वनेन नः पाहि चापज्यानिस्वनेन च शिरसे स्वाहा ओम प्राच्यां रक्ष प्रतीच्यां च चंडिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी शिखायै वषट् ओम सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थ घोराणि तैरक्षास्मान् सदा भुवं कवचाय हुम ओम खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वौषट् ओम सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते अस्त्राय भट ओम ध्यान ओम विद्युद्दावसमप्रभाम मृगपतिस्कंधस्थिताम भीषणाम कन्या विकरवालखेट विलसत हस्ताभिरासेविताम हस्तैश्चक्रगदासिखेट विशिकान चापं गुणं तर्जनीम विभ्राणामनलात्मिकां शशिधराम दुर्गां त्रिनेत्रां भजे ओमत श्री ऋग्वेदोक्तं देवे सूक्तं ओम अहमित्यष्टर्चस्य सूक्तस्य वागाम्भृणि ऋषिः सच्चित्सुखात्मकः सर्वगतः परमात्मा देवता द्वितीयाय रुचो जगति शिष्टानां त्रिष्टुप् छन्दः देवी महात्म्यपाठे विनियोगः ध्यानम् ओम सिंहस्था शशिशेखरावरकत प्रख्यैः चतुर्भिर्भुजैः शंखं चक्रधनुश्शरांश्च ददति नेत्रैस्त्रिविश्शोभिता आमुक्तांगदहार कंकणरणत काञ्चीरणन्नूपुरा दुर्गा दुर्गतिहारिणी भवतु नो रत्नोल्लसत्कुण्डला देवी सूक्तम् ओम अहम रुद्रेभिर्वसुभिश्चरामि अहम आदित्यैरुत विश्वदेवैः अहम मित्रावरुणो वा विभर्मि अहम इंद्राग्नि अहम अश्विनो वा अहम सोममाहनसं विभर्मि अहम त्वष्टारमुत पूषणं भगम् अहम ददामि द्रविणं हविष्मते सुप्राव्ये यजमानाय सुन्वते अहम राष्ट्री संगमनी वसूनाम चिकतुषे प्रथमा यज्ञानाम ताम मा देवा व्यतदु पुरुत्रा भूरिस्थात्राम भूर्यावेशयन्तेम मयासो अन्नवत्ति यो विपश्यते यः प्राणिति यहीं शृणोति उक्तम अमन्तवो मां त उपक्षयन्ति श्रुति श्रुत श्रद्धिवन्ते वदामि अहमेव स्वयं इदं वदामि जुष्टं देवेभिरुतमानुषेभिः यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे श्रवे हन्तवाउ अहं जनाय समदं कृणोमि अहं द्यावा पृथ्वी आविवेश अहं सुमे पितरं अस्य मूर्धन्न मम योनिरप्स्वन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वः ताम ओम द्याम वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवामि आरभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यै तावती महिना संबभूव ओम शांति शांति शांतिः ओम अथ तंत्रोक्तम देवी सूक्तम ओम नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भोभृतां लक्ष्म्यै सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै
ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्याति रौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुवायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्रे भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः क्षितिरूपेण या कृत्स्नम् एतद् व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुतासुरैः पूर्वमभीष्टसंश्रियात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः या साम्प्रतं चोद्धत दैत्यतापितैः अस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः इति श्री अथ प्रादानिकं रहस्यम् ओम् अस्य श्री सप्तशती रहस्यत्रयस्य नारायण ऋषिः अनुष्टुप् छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवता यथोक्त फल अवाप्त्यर्थं जपे विनियोगः फलं च अस्मिन् जनम् एव ब्रह्मात्मैक्यबोध फलं च सनातनस्वैति संस्कृतेः पुनरुत्थान पुनर्जागरण विश्वव्याप्ति प्रचारम् फलं च समस्त मानवाणि सौभ्रातृत्वं समस्त जीवकोटि सुखशान्तिः ओम अथ राजा उवाच भगवन्नवतारा मे चण्डिकाया स्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसे आराध्यं यन्मया देव्याः स्वरूपं येन च द्विजा विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे ऋषिरुवाच इदं रहस्यं परमं अनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवावाच्यन्नराधिप सर्वस्याद्या महालक्ष्मीः त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता मातुलुङ्गं गदां खेटं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धने तप्त काञ्चन वर्णाभा तप्त काञ्चन भूषण शून्यं तत् अखिलं स्वेन पूरयामास तेजसा शून्यं तत् अखिलं लोकं विलोक्य परमेश्वरे बभार परमं रूपं तमसा केवलेन हि सा भिन्नाञ्जन सङ्काशा
दंष्ट्रांकितवरानन विशालोचनानारी बभूवतनु मध्यमा खड्गपात्रशिरःकेटैः अलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणाः शिरस्रजम् सा प्रोवाच महालक्ष्मीम् तामसी प्रमदोत्तमा नाम कर्म च मे मातः देहि तुभ्यं नमो नमः ताम प्रोवाच महालक्ष्मीः तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी क्षुधातृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधीते सोष्णुते सुखम् तामित्युक्त्वा महालक्ष्मीः स्वरूपमपरनृपा सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूववरा नारी नामान्यस्य च सा ददौ महाविद्या महावाणी भारती वाक् सरस्वती आर्या ब्राह्मी कामधेनुः वेदगर्भा च धीश्वरे अथोवाच महालक्ष्मीः महाकालीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपदः इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन् विधे विरिञ्चेति धातरित्याहतं नरं श्रीः पद्मे कमले लक्ष्मीति आहमाता च तां स्त्रियं महाकाली भारती च मिथुने सृजतः सह एतयोरभिरूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकाली सितां स्त्रियं सरुद्रः शङ्करः स्थाणुः कपर्दी च त्रिलोचनः त्रैविद्या कामधेनुः सा स्त्रीभाषाक्षरास्वरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशः वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा एवं युवतयः सद्यः पुरुषत्वं प्रभेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदाम वासुदेवाय च श्रियं स्वरया सह सम्भूय विरिञ्चोण्डमजीजरत् विभेद भगवान् रुद्रः तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादि कार्यजात बभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं उपोषपालयामास तल्लक्ष्म्या सह केशवः सञ्जहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीर्महाराज सर्वसत्त्वमहेश्वरी निराकारा च साकारा सैव नानाभिधानभृत् नानाभिधानभृत् नामान्तरैर्निरूप्येष नाम्नान्येन केनचित् नामान्तरैर्निरूप्यैष नाम्नान्येन केनचित् ओम् इति प्राधानिकं रहस्यं सम्पूर्णम् ओम् अथ वैकृतिकं रहस्यं ऋषिर्वाच ओम् त्रिगुणा तामसी देवी सात्विकी या त्रिधोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरेरुक्ता महाकाली तमोगुणा मधुकैटवनाशार्थं यां तुष्टा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशरथं स्ट्रासा भीमरूपा विभूमिपा रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियः खड्गबाणगदाशूला चक्रशङ्खभुषुण्डिभृत परिगङ्कान्मुखं शीर्षं निश्च्योतद्रुद्रं ददौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशी कुर्यात् पूजा कर्तुश्चराचरं सर्वदेवशरीरेभ्यः याविर्भूतामितप्रभा त्रिगुणा सा महालक्ष्मीः साक्षान्महिषवर्धिने श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा नीलजङ्घोरुन्मदा सुचित्रजगना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सते
आयुधान्यत्र वक्षन्ते दक्षिणादः करक्रमात् अक्षमाला च कमलं बाणोऽसि कुलशङ्करा चक्रं त्रिशूलं परशुः शंखो घंटा च पाशकः शक्तिर्दण्डश्चर्म चापं पानपात्रं कमण्डलुः अलङ्कृतभुजामेभिः आयुधैः कमलासनां सर्वदेवमयीं ईशां महालक्ष्मीम् इमां नृप पूजयेत् सर्वलोकानां स देवानां प्रभुर्भवेत् गौरी देहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणे ददौ चाष्टभुजौ बाण मुसरे शूलचक्रभृत शङ्खं घण्टां लाङ्गलं च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छते निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणे इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः कृतगासां निशामया महालक्ष्मीर्यदा पूज्य महाकाली सरस्वते दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयं विरिञ्चिः स्वरया मध्ये रुद्रो गौर्या च दक्षिणे नामे लक्ष्म्याभिषिकेशः पुरतो देवतात्रयं अष्टादशभुजा मध्ये वामे चास्यादशानन दक्षिणेष्टभुजा लक्ष्मीः महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यौ च सम्पूज्यौ सर्वानिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणे नवास्याः शक्तयः पूज्याः तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैः महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरे वैशान्तकनीयेन पूजिता स जगत्प्रभुः पूजयेत् जगतां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिविरलङ्कारैः गन्धपुष्पैस्तथा क्षतैः धूपैर्दीपैश्च नैवेद्यैः नानाभक्षसमन्वितैः रुधिराक्तेन वलिना मांसेन सुरया नृपा बलिम् आंसादिपूजेयं विप्रवर्ध्यामयेरिता तेषां किल सुरा मांसैः नोक्ता पूजा नृपक्वचितो प्रणामाचमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैः भक्तिभावसमन्वितैः वामभागे ग्रतो देव्याः छिन्नशीर्षं महासुरं पूजयन्महिषं येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धर्ममीश्वरं वाहनं पूजयेद्देव्याः द्रुतं येन चराचरं कुर्याच्च स्तवनं धीमान तस्या एकाग्रमानसः ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्थं तु न जपेत् जपन् छिद्रमवाप्नुयात् प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापयेज्जगद्धात्रीं मुहुर्मुहुरतन्द्रितः प्रतिश्लोकं च जुहुयात् पायसं तिलसर्पिषा जुहुयात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः भूयो नाम पदैर्देवीं पूजयेत् सुसमाहितः प्रयतः प्राञ्जलिः प्रह्वः प्रणम्यारोप्य चात्मनि सुचिरं भावेदीशां चण्डिकां तन्मयो भवेत् एवं यः पूजयेद् भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान्यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यानि पुण्यानि निर्दहेत् परमेश्वरी भस्मीकृत्यास्य पुण्यानि निर्दहेत् स महेश्वरी भस्मीकृत्यास्य पुण्यानि निर्दयेत् परमेश्वरे तस्मात् पूजय भूपाल सरलोकमहेश्वरीम् यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति वै कृतिकं रहस्यं सम्पूर्णम्। ओं सर्वं श्रीमातु चरणारविन्दार्पणमस्तु। ओं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेव अवशिष्यते।